वैरीनाशकर श्रीकालिकाकवचम्। कैलासशिखरासीनं शङ्करं वरदं शिवं देवी प्रपच्छ सर्वज्ञं देवदेवं महेश्वरं। देव्युवाच भगवन् देवदेवेश देवानां मोक्षदप्रभो प्रब्रूहि मे महाभागा गोप्यं यद्यपि च प्रभो। शत्रूणां येन नाशः स्यादात्मनो रक्षणं भवेत् परमैश्वर्यमतुलं लभेद्येन हि तद्वद। भैरव उवाच वक्ष्यामि ते महादेवी सर्वधर्महिताय च अद्भुतं कवचं देव्यः सर्वरक्षाकरं नृणां सर्वारिष्टप्रशमनं सर्वोपद्रवनाशनं सुखदं भोगदं चैव वर्षाकर्षणमद्भुतम्। शत्रूणां संक्षयकरं सर्वव्याधिनिवारणं दुःखिनो ज्वरिणश्चैव स्वाभीष्टप्रहतास्तथा भोगमोक्षप्रदं चैव कालिकाकवचं पठेत्। अस्य श्रीकालिकाकवचस्य भैरवऋषिः, अनुष्टुप्छन्दः, श्रीकालिका देवता, मम शत्रुसंहारार्थं जपे विनियोगः। करन्यासः। ॐ क्रां अङ्गुष्ठाभ्यां नमः। ॐ क्रीं तर्जनीभ्यां नमः। ॐ क्रूं मध्यमाभ्यां नमः। ॐ क्रैं अनामिकाभ्यां नमः। ॐ क्रौं कनिष्ठिकाभ्यां नमः। ॐ क्रः करतलकरपुष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ क्रां हृदयाय नमः। ॐ क्रीं शिरसे स्वाहा। ॐ क्रूं शिखाय वौषट्। ॐ क्रैं कवचाय हुं। ॐ क्रौं नेत्रत्रयाय वौषट्। ॐ क्रं अस्त्राय फट्। ध्यानम्। ध्यायेत्कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलप्राख्यां शत्रुसङ्गविधारिणीं नरमुण्डं तथा खड्गं कमलं च वरं तथा बिभ्राणां रक्तवसनां दंष्ट्राय घोररूपिणीम् अट्टाट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमालाविभूषिताम् इति ध्यात्वा महादेवीं ततस्तु कवचं पठेत्। अथ कवचम्। ॐ कालिका घोररूपाभ्या सर्वकामप्रदा शुभा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ह्रीं ह्रीं सर्वरूपिणीं चैव ह्रीं ह्रीं हूं रूपिणीं तथा ह्रीं ह्रीं क्षें क्षें स्वरूपा सा सदा शत्रून् विदारयेत्। श्रीं ह्रीं ऐं रूपिणी देवी भवबन्धविमोचिनी। हूं रूपिणी महाकाली रक्षास्मान् देवि सर्वदा। यथा शुम्भो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियम्। ब्राह्मी शैवी वैष्णवी च वाराही नारसिंहिका कौमायेन्द्री च चामुण्डा खादयन्तु मम द्विषः। सुरेश्वरी घोररूपा चण्डमुण्डविनाशिनी मुण्डमालावृताङ्गी च सर्वतः पातु मां सदा। हरां ह्रीं कालिके घोरद्रंष्ट्रे रुधिरप्रिये रुधिरपूर्णवक्त्रे रुधिरावृत्तितस्तनी मम शत्रून् खादय खादय हिंस हिंस मारय मारय भिन्दि भिन्दि छिन्दि छिन्दि उच्चाटय उच्चाटय द्रावय द्रावय शोषय शोषय स्वाहा। ॐ जय जय किरि मर्दय मर्दय मोहय मोहय हर हर मम रिपुं ध्वंसय ध्वंसय भक्षय भक्षय त्रोटय त्रोटय यातु दाननी चामुण्डी सर्वजनान् राज्ञो राजपुरुषान् स्त्रियो वशान् कुरु कुरु तनु तनु धान्यं धनमाश्वाश्च गजांश्च रत्नानि दिव्यकामिनिः पुत्रान् राज्यं प्रियं देहि देहि यच्छय यच्छय। क्षां क्षीं क्षूं क्षैं क्षौं क्षः स्वाहा। इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा। ये पठन्ति सदा तेषां ध्रुवं नश्यन्ति शत्रवः। प्रलयः सर्वव्याधीनां भवतीह न संशयः। धनहीनः पुत्रहीनः शत्रवस्तस्य सर्वदा। सहस्रपठनात् सिद्धिः कवचस्य भवेत्तदा। ततः कार्याणि सिद्ध्यन्ति यथा शङ्करभाषितम्। श्मशानाङ्गारमादाय चूर्णीकृत्य प्रयत्नतः पादोदकेन सृष्ट्वा चलिखोलोहशलाकया भूमौ शत्रून् हीनरूपान् उत्तराशिरसस्तथा। हस्तं दत्त्वा तु हृदये कवचं तु स्वयं पठेत्। शत्रो प्राणप्रतिष्ठां तु कुर्यान्मन्त्रेण मन्त्रवित्। हन्यादस्त्रप्रहारेण शत्रुर्गच्छेद्यमालयम्। ज्वलदङ्गारतापेन भवन्ति ज्वरिणोरयः। प्रोक्षणैर्वामपादेन दरिद्रो भवति ध्रुवम्। वैरिनाशकरं प्रोक्तं कवचं वश्यकारकं परमैश्वर्यदं चैव पुत्रपौत्राधिवृद्धिदम्। प्रभातसमये चैव पूजाकाले च यत्नतः सायङ्काले तथा पाठात् सर्वसिद्धिर्भवेद्ध्रुवम्। शत्रुरुच्चाटनं याति देशाश्च विच्युतो भवेत्। पश्चात्किङ्करमाप्नोति सत्यं सत्यं न संशयः। शत्रुनाशकरं देवी सर्वसम्पत्प्रदे शुभे। सर्वदेवस्तुते देवी कालिके त्वां नमाम्यहम्। इति श्रीरुद्रायमले कालिकाकल्पे वैरिनाशकरं नाम श्रीकालिकाकवचम्।